ఇప్పుడు శ్రీ సుబ్రహ్మణ్య సహస్రనామావళి. ఓం అచింత్యశక్తయే నమః. ఓం అనఘాయ నమః. ఓం అక్షోభ్యాయ నమః. ఓం అపరాజితాయ నమః. ఓం అనాథవత్సలాయ నమః. ఓం అమోఘాయ నమః. ఓం అశోకాయ నమః. ఓం అజరాయ నమః. ఓం అభయాయ నమః. ఓం అచ్యుతారాయ నమః. ఓం అఘహరాయ నమః. ఓం అగ్రగణ్యాయ నమః. ఓం అత్రిజాసుతాయ నమః. ఓం అనంతమహిమ్నే నమః. ఓం అపారాయ నమః. ఓం అనంతసౌఖ్యప్రదాయ నమః. ఓం అవ్యయాయ నమః. ఓం అనంతమోక్షదాయ నమః. ఓం అనాదయే నమః. ఓం అప్రమేయాయ నమః. ఓం అక్షరాయ నమః. ఓం అచ్యుతాయ నమః. ఓం అకల్మషాయ నమః. ఓం అభిరామాయ నమః. ఓం అగ్రధుర్యాయ నమః. ఓం అమితవిక్రమాయ నమః. ఓం అతులాయ నమః. ఓం అమృతాయ నమః. ఓం అఘోరాయ నమః. ఓం అనంతాయ నమః. ఓం అనంతవిక్రమాయ నమః. ఓం అనాథనాథాయ నమః. ఓం అమలాయ నమః. ఓం అప్రమత్తాయ నమః. ఓం అమరప్రభవే నమః. ఓం అరిందమాయ నమః. ఓం అఖిలాధారాయ నమః. ఓం అణిమాదిగుణాగ్రగణ్యయే నమః. ఓం అగణ్యాయ నమః. ఓం అచంచలాయ నమః. ఓం అమరస్తుత్యాయ నమః. ఓం అకళంకాయ నమః. ఓం అమితాసనాయ నమః. ఓం అగ్నిభువే నమః. ఓం అనవద్యాంగాయ నమః. ఓం అద్భుతాయ నమః. ఓం అభీష్టదాయకాయ నమః. ఓం అతీంద్రియాయ నమః. ॐ अमेयात्मने नमः। ॐ अदृश्याय नमः। ॐ अव्यक्तलक्षणाय नमः। ॐ आपद्विनाशनाय नमः। ॐ आर्याय नमः। ॐ आद्याय नमः। ॐ आगमसंस्थिताय नमः। ॐ आर्तसंरक्षणाय नमः। ॐ आद्याय नमः। ॐ आनन्दाय नमः। ॐ आर्यसेविताय नमः। ॐ आश्रितेष्टार्थवरदाय नमः। ॐ आनन्दिने नमः। ॐ आर्तफलप्रदाय नमः। ॐ आश्चर्यरूपाय नमः। ॐ आनन्दाय नमः। ॐ आपन्नार्तिविनाशनाय नमः। ॐ विभवक्त्रानुजाय नमः। ॐ इष्टाय नमः। ॐ इभासुरहरात्मजाय नमः। ॐ इतिहासश्रुतिस्तुत्याय नमः। ॐ इन्द्रभोगफलप्रदाय नमः। ॐ इष्टापूर्तफलप्राप्तये नमः। ॐ इहामुत्रेष्टफलदाय नमः। ॐ इष्टदाय नमः। ॐ इन्द्रवन्दिताय नमः। ॐ ईडनीयाय नमः। ॐ ईशपुत्राय नमः। ॐ ईप्सितार्थप्रदायकाय नमः। ॐ ईतिभीतिहराय नमः। ॐ ईड्याय नमः। ॐ ईषणत्रयवर्जिताय नमः। ॐ उदारकीर्तये नमः। ॐ उद्योगिने नमः। ॐ उत्कृष्टाय नमः। ॐ उरुपराक्रमाय नमः। ॐ उत्कृष्टशक्तये नमः। ॐ उत्साहाय नमः। ॐ उदाराय नमः। ॐ उत्सवप्रियाय नमः। ॐ उजृम्भाय नमः। ॐ उद्भवाय नमः। ॐ उग्राय नमः। ॐ उग्रलोचनाय नमः। ॐ उन्मत्ताय नमः। ॐ उग्रशमनाय नमः। ॐ उद्वेगघ्नाय नमः। ॐ उरगेश्वराय नमः। ॐ उरुप्रभावाय नमः। ॐ उदीर्णाय नमः। ॐ उमासूनवे नमः। ॐ उदारधिये नमः। ॐ ऊर्ध्वरेतस्तुताय नमः। ॐ ऊर्ध्वगतिदायकाय नमः। ॐ ऊर्ध्वपालकाय नमः। ॐ ऊर्जिताय नमः। ॐ ऊर्ध्वकाय नमः। ॐ ऊर्ध्वाय नमः। ॐ ऊर्ध्वलोकैकनायकाय नमः। ॐ ऊर्जस्वते नमः। ॐ उदाराय नमः। ॐ ऊर्जितोर्जितशासनाय नमः। ॐ ऋषिदेवगणस्तुताय।